आदित्यहृदय स्तोत्रम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतेश्च समागम्य दृष्टुमभ्यागतोरणम् उपागम्याद्ब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपेन्नित्यम् अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पतिकवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवः साध्या यश्विनो मरुतो मनुः वायुर्वहिनी प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णदृश्यो भानुः हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरो मथनः शम्भो त्वष्टा मार्तण्डको शुभान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदि ऋगयजुषामपारगः धनावृष्टिरपां मित्रः विन्ध्यवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय शारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानां च्युतेशाय सूर्याय दित्यवर्चसे भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभ्याय वहनये विश्वकर्मणे नमस्तमो विनिघ्नाय रवये लोकसाक्षिणे। नाशत्येष वैभूतं तदेव सृजति प्रभु पायत्येष तपत्येषः वर्षत्येष गभस्तिभिः। एष सप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः। पूजयस्वेनमेकाग्रह देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजः नष्टशोको भवत्तदा धारयामास सुप्रीतः राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्यं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य दृष्टात्मा युद्धाय समुपागतं। सर्वयत्नेन महता वधे तस्य धृतो भवत्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतेश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्याद्ब्रवीद् रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं। जयावहं जपेन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं। चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं। पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः। एष देवासुरगणान् लोकान् पतिकवस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः। महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वशवः साध्या यश्विनौ मरुतो मनुः। वायुर्वहिनी प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णदृश्यो भानुः हिरण्यरेता दिवाकरः। हरिदश्वः सहस्रार्चि सप्तसप्तिर्मरीचिमान्। तिमिरो मथनः शम्भु त्वष्टा मार्तण्डको शुभान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदि ऋगयजुषामपारगः। धनावृष्टिरपां मित्रः विन्ध्यवीथि प्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मान् नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय शारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्तण्डाय नमो नमः। ब्रह्मेशानां च्युतेशाय सूर्याय दित्यवर्चसे। भास्वते सर्वभक्ष्याय रौद्राय वपुषे नमः। तमोघ्नाय हिमग्नाय शत्रुघ्नाय मितात्मने। कृतघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभ्याय वहनये विश्वकर्मणे। नमस्तमो विनिघ्नाय रवये लोकसाक्षिणे। नाशत्येष वैभूतं तदेव सृजति प्रभु। पायत्येष तपत्येषः वर्षत्येष गभस्तिभिः। एष सप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्व एष रवि प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् नावसीदति राघवः। पूजयस्वेनमेकाग्रः देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतच्छ्रुत्वा महातेजः नष्टशोको भवत्तदा। धारयामास सुप्रीतः राघवः प्रियतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्यं शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य दृष्टात्मा युद्धाय समुपागतं। सर्वयत्नेन महता वधे तस्य धृतोऽभवत्। अथ रविर्वदननिरक्ष्य रामं मुदितामना परमं प्रहृष्यमाणः। निशिचरपतिं समक्षं विदित्वा सुरगणः मध्यगतो वचस्त्वरेति। इति श्रीमद् रामायणे वाल्मीकये आदिकाव्ये युद्धकाण्डे 150तमः सर्गः।